श्री नवग्रह पीडाहरिस्तोत्रम् ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थान संभूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थान संभूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थान संभूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थान संभूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थान संभूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः
उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः
मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीड़ां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीड़ां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीड़ां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीड़ां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे ममः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः
रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषामिस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुचोर्ध्वकेशश्च पीडां हरतु मे सिगिः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे ममः इति श्री नवग्रह पीडाहरिस्तोत्रम् सम्पूर्णम्।